योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। श्लोकं पश्यामः। शिव शिरश्चार्वं स्वर्गात् पशुपति शिरस्तः क्षितिधरं महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् अधोधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातशतमुखः। पुनः एकवारं वदामि। शिरश्चार्वं स्वर्गात् पशुपति शिरस्तः क्षितिधरं महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् अधोधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातशतमुखः। पदच्छेदं कुर्मः। प्रथमं शिरः शार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरं महीध्रात् उत्तुङ्गात् इति तत्र छेदः करणीयः। सन्धिं कुर्मः चेत् महीध्रादुत्तुङ्गाद् इति जष्त्वं भवति। यदि छेदः क्रियते महीध्रात् उत्तुङ्गात् इति छेदः। अवनिम् अवनेश्चापि तत्रापि सन्धिः अस्ति, विसर्गसन्धिः दीर्घसन्धिः। अवनेः च अपि अनन्तरं जलधिम् अधः अधः अधोधः अधः अधः गङ्गा इयं गङ्गेयम् इति गुणसन्धिः भवति तत्र। गङ्गा इयं गङ्गेयम् इति गुणः। पदम् उपगता स्तोकम् अथवा विवेकभ्रष्टानां विवेकभ्रष्टानाम् इति समस्तं पदं भवति विनिपातः शतमुखः। छेदः करणीयः। अन्वयं पश्यामः इदानीम्। विवेकभ्रष्टानां विनिपातः शतमुखः भवति इति अत्र कविना उच्यते। कोऽर्थः? विवेकभ्रष्टानां विवेकशून्यानां विवेकहीनानां जनानां विनिपातः विनिपातः इत्यस्य पतनम् इत्यर्थः। आङ्ग्लभाषायां फाल् इत्युच्यते किल, तदेव विनिपातः पतनम्। विवेकभ्रष्टानां पतनं कथं भवति? शतमुखः भवति इत्युच्यते। शतमुखः कीदृशं भवति पतनं? शतमुखं भवति। यदि पतनम् इत्युच्यते तर्हि तस्य विशेषणं शतमुखम् इति वक्तव्यम्। विनिपातः इति अत्र पुल्लिङ्गे उक्तः, तस्मात् शतमुखः इति उच्यते। अत्र शतमुखः इत्यस्य कोऽर्थः? शतं हण्ड्रेड् इति अर्थः, सङ्ख्या अस्ति किल। परन्तु अत्र शतम् इत्यस्य शतमुखः इत्यस्य बहुप्रकारः अनेकविधः इत्यर्थः भवति। शतम् इति अत्र अनेकवचनः। शतमुखः इत्यस्य शतं मुखानि यस्य इत्युक्ते अनेकानि बहूनि मुखानि द्वाराणि यस्य सः शतमुखः इत्यर्थः भवति अत्र।
तर्हि वाक्यस्य कोऽर्थः भवति विवेकभ्रष्टानां यः विनिपातः भवति सः शतमुखः भवति न एकप्रकारः नाशः तेषां सम्भवति परन्तु अनेकप्रकारः अनेकविधः बहुविधः नाशः तेषां सम्भवति इति तात्पर्यम् विवेकभ्रष्टानां न केवलम् एकविधनाशः तेषां भवति परन्तु अनेकविधानि अनेकविधयः विपत्तयः सम्भवन्ति तेषां जीवने इत्यर्थः अवगन्तव्यः अस्तु तेषां पतनस्य विवेकभ्रष्टानां पतनस्य उपमानरूपेण अत्र गङ्गायाः पतनस्य वर्णनं क्रियते कविना तदेव इयं गङ्गा इति आरभ्यते इयम् इत्यस्य दिस् इत्यर्थः किल दट् विच् इस् इन् फ्रण्ट् आफ् यु यु पायिण्ट् टु इट् इयम् इति उच्यते इयम् इत्युक्ते का गङ्गा अस्माकं पुरतः दृश्यमाना भूमौ दृश्यमाना गङ्गा इत्यर्थः एषा भूमौ दृश्यमाना गङ्गा तस्याः विषये किम् उच्यते इयं गङ्गा अधः अधः स्तोकं पदम् उपगता इयं गङ्गा अधः अधः नीचैर्नीचैः अत्यन्तं नीचैः स्तोकं पदम् अल्पं स्थानं स्तोकम् इत्यस्य अल्पम् इत्यर्थः अधः अधः अल्पं नीचैर्नीचैः अल्पं पदं पदम् इत्यस्य स्थानम् इत्यर्थः इयं गङ्गा नीचैर्नीचैः अल्पं स्थानम् उपगता प्राप्ता सा गङ्गा अल्पं स्थानं प्राप्ता कथं सा अत्यन्तम् अल्पं देशं प्राप्तवती इति चेत् उच्यते अमरवाहिनी गङ्गा पुरा भगीरथेन स्वपूर्वजानां सगरकुमाराणाम् ऊर्ध्वलोकप्राप्त्यर्थं भुवम् आनीता इत्याख्यां पुराणकथां वयं सर्वे जानीमः एव अतिप्रसिद्धा कथा एतां कथाम् अवलम्ब्यैव अत्र उच्यते सा प्रथमं स्वर्गे आसीत् अमरवाहिनी स्वर्गे आसीत् अमराणां देशे स्वर्गे आसीत् सा गङ्गा सा प्रथमं स्वर्गात् शार्वं शिरः प्राप्ता उपगता प्रथमं तस्याः गतिः तस्याः गतेः अनुसरणं वयमपि कुर्मः चेत् प्रथमं सा स्वर्गे आसीत् स्वर्गात् सा कुत्र गतवती शार्वं शिरः गतवती प्रविष्टवती शर्वः इति परमेश्वरस्य अपरं नाम शार्वम् इत्युक्ते किं भवति ऐश्वरं परमेश्वरस्य इत्यर्थः भवति परमेश्वरस्य किमपि शार्वं यथा शिवस्य इदं शैवम् इत्युच्यते शर्वस्य इदं शार्वं शार्वं शिरः इत्यस्य परमेश्वरस्य शीर्षं मस्तकम् इत्यर्थः भवति प्रथमं स्वर्गात् शार्वं शिरः प्रविष्टा उपगता सा तत्र गतवती अनन्तरं किम् अभवत् ईश्वरस्य मस्तकात् पशुपतिशिरस्तः पशुपतिः परमेश्वरः तस्य शिरस्तः तस्य मस्तकात् कुत्र गतवती क्षितिधरं प्राप्ता क्षितिधरम् उपगता क्षितिधरः इत्यस्य पर्वतः इत्यर्थः क्षितिधरः भूधरः भूभृत् क्ष्माभृत् इत्यादयः शब्दाः पर्वतस्य पर्यायाः क्षितिधरं प्राप्तवती अत्र क्षितिधरः इत्युक्ते हिमालयश्रुति हिमालयपर्वतः इव सूच्यते कुतः इति चेत् स्वर्गात् स्वर्गात् परमेश्वरस्य मस्तकं तस्मात् परमेश्वरस्य मस्तकात् सा हिमालयपर्वतमेव प्राप्तवती किल अत्र क्षितिधरम् इति तस्य नामनोक्तं परन्तु हिमालयः इति अवगन्तव्यः क्षितिधरं प्राप्ता अनन्तरं क्रमेण हिमालय उत्तुङ्गात् महीध्रात् अवलिम् उत्तुङ्गात् अत्युच्चात्
अत्युच्चात् महीध्रात् महीध्रः इत्येतदपि शब्दः पर्वतस्य पर्यायः एव क्षितिः इत्युक्तेपि भूमिः मही इत्युक्तेपि भूमिरेव महीं धरति इति महीध्रः क्षितिं धरति इति क्षितिधरः महीध्रात् अवनिं प्राप्ता अनन्तरम् अपि च अवनेः जलधिं क्रमेण अवनेः पृथिव्याः कुत्र गतवती पृथिव्याः जलधिं समुद्रं प्रविष्टवती इत्येषा एव गङ्गायाः गतिः एतां गतिं पश्यामः चेत् तत्र किं दृश्यते सा क्रमेण अधः अधः स्थानम् एव प्राप्तवती इति दृश्यते एवम् इत्येवं प्रकारेण अधः अधः नीचैर्नीचैः स्तोकं पदम् उपगता गङ्गा एवमेव विवेकभ्रष्टानां गतिरपि भवति इति सूच्यते कविना अथवा अथवा इत्यस्य बहवः अर्थाः भवितुम् अर्हन्ति अथवा इत्यस्य प्रायेण और् इत्यर्थः एव भवति परन्तु अत्र एवं गङ्गायाः गतिः अस्ति पर्हाप्स् विवेकभ्रष्टानां विनिपातः शतमुखः एवमेव भवति इति पर्हाप्स् इत्यर्थे अथवा अत्र स्वीकरणीयः अथवा इत्यस्य पर्हाप्स् इति आङ्ग्लभाषायां यद्वदामः तत् तदर्थः स्वीकरणीयः अत्र अपरोपि विषयः अस्ति विवेकभ्रष्टानाम् इति पदस्य प्रयोगः क्रियते कविना न तु विवेकहीनानाम् अथवा विवेकशून्यानाम् इति तत्र सौन्दर्यं वर्तते कुतः इति चेत् केचन जनाः स्वभावदुष्टाः अथवा मूर्खाः भवन्ति ते सर्वकालेपि विवेकशून्याः एव परन्तु विवेकभ्रष्टाः इति वदामः चेत् तत्पदं सद्विचारात् च्युतानां जनानां द्योतकं भवति ये कदाचित् विवेकिनः विचारशीलाः आसन् परम् इदानीं भ्रष्टाः यदा तादृशाः जनाः स्वविवेकार्जित उन्नतस्थानात् प्रमत्ताः अथवा भ्रष्टाः भवन्ति तदा यां गतिं ते प्राप्नुवन्ति सा अतिभयङ्करा भवति इत्येतदेव अस्मिन् श्लोके कविः सूचयति ते सर्वतोमुखीं विपत्तिं प्राप्नुवन्ति यथा गङ्गा प्राप्तवती अनेकविधविपत्तिं विपत्तिं यदा यथा सा प्राप्तवती एवमेव एते जनाः अपि सर्वतोमुखीं विपत्तिं प्राप्नुवन्त्येव इत्येवं गङ्गायाः उदाहरणमाध्यमेन कविः विवेकस्य परमावश्यकत्वं सूचयति अस्मिन् श्लोके एकवारं पुनः अन्वयं पठामः इयं गङ्गा स्वर्गात् शार्वं शिरः एषा गङ्गा स्वर्लोकात् परमेश्वरस्य मस्तकं पशुपतिशिरस्तः क्षितिधरं पशुपतेः परमेश्वरस्य मस्तकात् हिमालयाख्यं क्षितिधरं पर्वतम् उत्तुङ्गात् महीध्रात् अवनिम् अत्युच्चात् हिमालयपर्वतात् भूमिम् अपि च अवनेः जलधिम् अपि च पृथिव्याः समुद्रम् एवम् इत्येवं प्रकारेण अधः अधः नीचैर्नीचैः स्तोकं पदम् उपगता अत्यल्पं देशम् अत्यल्पं स्थानं प्राप्ता अथवा युक्तमेव तस्मात् कारणात् युक्तमेव अथवा एवं वक्तुं शक्यते किल किं विवेकभ्रष्टानां विनिपातः शतमुखः भवति विवेकात् ये जनाः भ्रष्टाः भवन्ति तेषां पतनं शतमुखः भवति बहुप्रकारकः भवति भवति इति स्पष्टमेव किल इति कविः पृच्छति अस्तु इदानीं केषाञ्चन श्लोकस्थपदानां परिचयं पश्यामः
शिरः अस्ति इदं नपुंसकलिङ्गपदम् पुल्लिङ्गवत् भाति परन्तु नपुंसकारान्तः नपुंसकलिङ्गशब्दः शिरः शिरसि शिरांसि शिरः शिरसि शिरांसि इत्येव अस्य रूपाणि भवन्ति तस्मादेव कारणात् विशेषणमपि अत्र नपुंसकलिङ्गे एव अस्ति पश्यन्तु शार्वं शिरः इत्येव उक्तं न तु शार्वः शिरः इति नपुंसकलिङ्गशब्दः शिर शिरस् इति मूलशब्दः सकारान्तः नपुंसकलिङ्गशब्दः शिरः स्वर्गात् पशुपतिशिरस्तः पशुपतिः पशूनां पतिः पशुपतिः परमेश्वरस्य अपरन्नाम दृष्टम् अत्र पशुपतिशिरस्तः इत्यत्र तकारः श्रूयते किल तसिल् इति कश्चन तद्धितप्रत्ययः अत्र प्रयुक्तः तसिल् इति प्रत्ययस्य नाम तकारः एव शिष्यते तत्र पञ्चम्यर्थे उपयुज्यते पञ्चमी विभक्त्यर्थे उपयुज्यते अत्रापि पश्यामः चेत् पशुपतिमस्तकात् पशुपतिशिरसः इत्येतदर्थमेव अत्रापि अयं प्रत्ययः बोधयति पशुपतिशिरस्तः इत्युक्ते फ्रम् पशुपतिशिरस् इत्यर्थः पञ्चम्यर्थे उपयुक्तः यथा उदाहरणार्थं उदाहरणार्थं पश्यामः चेत् अहं चेन्नैनगरात् दिल्लीं गच्छामि इति वक्तव्यं चेन्नैनगरात् अत्र पञ्चमी अस्ति चेन्नैनगरात् अत्र चेन्नैतः इति वक्तुं शक्यते चेन्नैतः दिल्लीतः विद्यालयतः गृहतः गृहतः अहम् आपणं गच्छामि इत्यादयः प्रयोगाः कर्तुं शक्यन्ते पञ्चम्यर्थे उपयुज्यते अयं प्रत्ययः तसिल् इति तस्य नाम अनन्तरं क्षितिधरः महीध्रः इत्येतदुभयमपि क्षितिधरं महीध्रात् इति क्षितिधर क्षितिधरशब्दस्य महीध्रशब्दस्य प्रयोगः अत्र अत्र दृश्यते एतदुभयमपि पर्वतमेव द्योतयति महीं धरति इति महीधर महीध्रः क्षितिं धरति इति क्षितिधरः मही क्षितिः क्ष्मा अवनिः मेदिनी गोत्र उः पृथिवी पृथिवी एते सर्वे भूमिपर्यायाः शब्दाः मही क्षितिः इत्यादयः अनन्तरं जलधिं जलधिः इत्युक्ते समुद्रम् इति दृष्टं जलानि धीयन्ते अस्मिन् इति जलधिः इति तस्य नाम अधः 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 इति अव्ययं गङ्गा इयं पदम् उपगता स्तोकम् अल्पम् इति अस्यापि अर्थं दृष्टमेव स्तोकम् अथवा विवेकभ्रष्टानां विवेकात् भ्रष्टाः विवेकभ्रष्टाः तेषां विवेकभ्रष्टानां भवति विनिपातः शतमुखः अस्यापि विग्रहः दृष्टः शतं मुखानि अनेकानि मुखानि भवन्ति यस्य अनेकानि मुखानि भवन्ति सः शतमुखः अनेकार्थे उपयुक्तः अत्र शतशब्दः अनन्तरम् अस्य अयं श्लोकः कस्मिन् वृत्ते रचितः इति पृच्छते चेत् शिखरिणी इति श्लोकस्यास्य वृत्तस्य नाम अत्यन्तं प्रसिद्धं वृत्तं बहुषु श्लोकेषु श्रूयते उदाहरणार्थं सौन्दर्यलहरीं स्वीकुर्मः चेत् तत्र सौन्दर्यलहरी इति सम्पूर्णः ग्रन्थः शिखरिणीवृत्ते एव रचितः वर्तते सर्वे श्लोकाः शिखरिणीवृत्ते एव दृश्यन्ते शिरःशार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरं शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् एवमेव गच्छति अनन्तरं अत्र सुप्रसिद्धस्य अलङ्कारस्यापि उपयोगः कृतः वर्तते कविना कोऽयं पर्यायालङ्कारः इति तस्य नाम किं तस्य लक्षणं तदपि बहु सुलभमेव
एकं क्रमेण क्रमेण अनेकस्मिन् पर्यायः इति तस्य लक्षणं यद्येकमेव वस्तु क्रमेण अनेकस्मिन् भवति अथवा क्रियते सः पर्यायः भवति एकं वस्तु स्वीकृत्य क्रमेण अनेकस्मिन् यदि तदेव वस्तु भवति चेत् तत्र पर्यायालङ्कारः इति कवीनां निर्णयः अत्र एकस्याः गङ्गायाः क्रमेण अनेकेषु आधारेषु स्थितिः कथ्यते किल तदेव अस्माभिः दृष्टम् एका एव गङ्गा सा बहुषु आधारेषु अत्र तस्याः स्थितिः बहुषु आधारेषु वर्ण्यते अस्मिन् श्लोके स्वर्ग पशुपतिमस्तक हिमालय भूमि समुद्रादिषु आधारेषु एकस्याः गङ्गायाः क्रमेण स्थितिवर्णनात् अत्र पर्यायालङ्कारः इति उच्यते